सौंदर्य हरी श्लोकास्ट वेटी वन टू थर्टी थर्टिन पनशिसि वैश्वानरमयीं निषन्नां शन्नाम् अप्युपरि कमलानां तव कलां महापद्माटव्यां हृदितमलमायेन मनसा महन्त पश्यन्तो दधति परमानन्दलहरी भवानी त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाञ्छन् कथयति भवानी त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायोज्यपदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्थं शम्भोर् अपरमपि शङ्के यदेतवद्रूपम् त्रिनयनं त्रिनयनम् कुचभ्यायानम्रम् कुटिलसिचूडालमकुटम् जगत्सुते धाता हरिरवति रुद्रक्षपयतिरस्कुर्वन्नेतत् स्वमपि वपुरी सस्थिरयति सदा पूर्व सर्वं तदितमनुगृह्णाति च त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादो वहनमणिपीठस्य निकटे स्थितहे ते सस्वन् मुकुलितकरो तं समकुटा विरिंची पञ्चत्वं व्रजति हरिराप्नोति विरतिं विना संकीनाशो भजति धनदोयाति निघनम् वितन्द्री माहेन्द्री विततिरपि सम्मिलितदृसा महा संहारेऽस्मिन् विहदति पति त्वत्पतिरसौ जपो जल्पशिल्पम् सकलमपि मुद् गति गतिप्रादक्षिण्य क्रमनमसनाद्याहुतिविधि प्रणामसंवेश सुखमखिलमात्मार्पणदृशा सपर्यापर्याय स्थव भवतु यन्मे विलसितम् सुधामप्या स्वाध्या मृत्युहरिणी विपद्यन्ते विश्वे विदिशतमखाद्याधिविशदा करालं यत्क्ष्वेलं कबलितवतः कालकलना शम्भोस्तन्मूलं तव जननिताटङ्कमहिमा किरीटं वैरिञ्चं परिहरपुरः कैटभिरः कटोरे कोटीरे स्खलसिजहिजं भारिमकुटं प्रनम्रेश्वेतेषु प्रसवमु प्रसभमुपयातस्य भवनं भवस्याभ्युथाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिर्जृमभिरनिमाद्याभिरभितो निषेव्ये नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यम् तस्य त्रिनयनसमृद्धिम् तृनयतु महासंवत्ताज्ञ विरचयति नीराजनविधिम्